ॐ श्रीभूवराहाय नमः। ॐ महीनाथाय नमः। ॐ पूर्णानन्दाय नमः। ॐ जगत्पतये नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ अनन्ताय नमः। ॐ दण्डगान्तकृते नमः। ॐ अव्ययाय नमः। ॐ अव्यक्ताय नमः। ॐ हिरण्याक्षान्तकृते नमः। ॐ पूर्णाङ्गाय नमः। ॐ पूर्णषाड्गुण्यविग्रहाय नमः। ॐ लयोतकविकाराय नमः। ॐ सर्वप्राणहिताय नमः। ॐ अनन्तरूपाय नमः। ॐ अनन्तश्रिये नमः। ॐ जितमन्यवे नमः। ॐ भयापहाय नमः। ॐ वेदान्तवेद्याय नमः। ॐ वेदिने नमः। ॐ वेदगर्भाय नमः। ॐ सनातनाय नमः। ॐ सहस्राक्षाय नमः। श्री पुण्यगन्धाय नमः। ॐ कल्पकृते नमः। ॐ क्षितिप्रदे नमः। ॐ हरये नमः। ॐ पद्मनाभाय नमः। ॐ सुराध्यक्षाय नमः। ॐ हेमाङ्गाय नमः। ॐ दक्षिणामुखाय नमः। ॐ महाकोलाय नमः। ॐ महाबाहवे नमः। ॐ सर्वदेव नमस्कृताय नमः। ॐ हृषीकेशाय नमः। ॐ प्रसन्नात्मने नमः। ॐ सर्वभक्त भयापहाय नमः। ॐ यज्ञप्रदे नमः। ॐ यज्ञकृते नमः। ॐ साक्षिणे नमः। ॐ यज्ञाङ्गाय नमः। ॐ यज्ञवराहाय नमः। ॐ हव्यपुजे नमः। ॐ हव्याय नमः। ॐ कृपाकराय नमः। ॐ देवहृते नमः। ॐ गुरुकान्ताय नमः। ॐ धर्मगुह्यकराय नमः। ॐ वृषाकवये नमः। ॐ अमेयात्मने नमः। ॐ मङ्गदंष्टाय नमः। ॐ नीलकेशाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री भूतात्मने नमः। ॐ श्री वेदनेत्राय नमः। ॐ श्री वेदहर्तृ शिरोहराय नमः। ॐ श्री वेदगुह्याय नमः। ॐ श्री सर्वदेवप्रवर्तकाय नमः। ॐ कबीराक्षाय नमः। ॐ श्री धृदात्मने नमः। ॐ श्री गम्भीरात्मने नमः। ॐ श्री अमरेश्वराय नमः। ॐ श्री आनन्दभवनाधीशाय नमः। ॐ श्री ब्रह्मनाथ समुद्भवाय नमः। ॐ श्री सिन्धुधीरनिवासिने नमः। ॐ श्री क्षेमकृते नमः। ॐ श्री सात्वदां पतये नमः। ॐ श्री इन्द्रधिरोदात्रे नमः। ॐ श्री जगद्दात्रे नमः। ॐ श्री महेन्द्रोद्दण्ड गर्वहाय नमः। ॐ श्री भक्तवत्सलाय नमः। ॐ श्री स्तोत्रोक्ताय नमः। ॐ श्री निजानन्दाय नमः। ॐ श्री रमापतये नमः। ॐ श्री स्तुतिप्रियाय नमः। ॐ श्री शुभाङ्काय नमः। ॐ श्री पुण्यश्रवणकीर्तनाय नमः। ॐ श्री सत्यकृते नमः। ॐ श्री सत्यसङ्कल्पाय नमः। ॐ श्री सत्यवाचे नमः। ॐ श्री सत्यविक्रमाय नमः। ॐ श्री सत्यात्मने नमः। ॐ श्री कालाधीताय नमः। ॐ श्री गुणाधीताय नमः। ॐ श्री परस्मै ज्योतिषे नमः। ॐ श्री परं धाम्ने नमः। ॐ श्री परमपुरुषाय नमः। ॐ श्रीपराय नमः। ॐ श्री कल्याणकृते नमः। ॐ श्री कवये नमः। ॐ श्री कर्त्रे नमः। ॐ श्री कर्मसाक्षिणे नमः। ॐ श्री कर्मकाण्डस्य सम्प्रदायप्रवर्तकाय नमः। ॐ श्री कर्मकृते नमः। ॐ श्री सर्वान्तकृते नमः। ॐ सर्वकाय नमः। ॐ सर्वदः सर्वपक्षाय नमः। ॐ श्री सर्वलोकपतये नमः। ॐ श्री श्रीमते नमः। ॐ श्री श्रीमुष्णेशाय नमः। ॐ श्री सुभेक्षणाय नमः। ॐ श्री सर्वदेवप्रियाय नमः। ॐ श्री साक्षिणे नमः। ॐ श्री सर्वकर्म समाराध्याय नमः। ॐ श्री भक्ताभीष्ट वरप्रदाय नमः। ॐ श्री अम्बुजवल्लीशाय नमः।